सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। नारायण अखिलगुरो भगवन्नमस्ते। नमस्ते दशकं 17 ध्रुवचरितम्। उत्तानपादनृपतेर् मनुनन्दनस्य मनुनन्दनस्य उत्तानपादनृपतेर् उत्तानपादनृपतेर् मनुनन्दनस्य मनुनन्दनस्य जाया बभूव सुरुचिर् जाया बभूव सुरुचिर् नितरामभीष्टा नितरामभीष्टा जाया बभूव सुरुचिर् जाया बभूव सुरुचिर् नितरामभीष्टा नितरामभीष्टा अन्यासु नीतिरिति भर्तृ अन्यासु नीतिरिति भर्तृ अनादृता सा अनादृता सा अन्यासु नीतिरिति भर्तृ अन्यासु नीतिरिति भर्तृ अनादृता सा अनादृता सा त्वामेव नित्यमगतेश् त्वामेव नित्यमगतेश् शरणं गता भूत् शरणं गता भूत् त्वामेव नित्यमगतेश् त्वामेव नित्यमगतेश् शरणं गता भूत् शरणं गता भूत् उत्तानपादनृपतेर्मनुनन्दनस्य उत्तानपादनृपतेर्मनुनन्दनस्य जाया बभूव सुरुचिर्नितरामभीष्टा जाया बभूव सुरुचिर्नितरामभीष्टा अन्यासु नीतिरिति भर्तृरणादृता सा अन्यासु नीतिरिति भर्तृ अनादृता सा त्वामेव नित्यमगतिः शरणं गता भूत् त्वामेव नित्यमगतिः शरणं गता भूत् उत्तानपादनृपतेर्मनुनन्दनस्य जाया बभूव सुरुचेर्नितरामभीष्टा अन्यासु नीतिरिति भर्तृरणादृता सा त्वामेव नित्यमगतिः शरणं गता भूत् अङ्के पितुः सुरुचिपुत्र अङ्गे पितुः सुरुचिपुत्र कमुत्तमं तम् कमुत्तमं तम् अङ्के पितुः सुरुचिपुत्र अङ्गे पितुः सुरुचिपुत्र कमुत्तमं तम् कमुत्तमं तम् दृष्ट्वा ध्रुवः किल सुनीति दृष्ट्वा ध्रुवः किल सुनीति सुतोऽधिरोक्ष्यन् सुतोऽतिरोक्ष्यन् दृष्ट्वा ध्रुवः किल सुनीति दृष्ट्वा ध्रुवः किल सुनीति सुतोऽधिरोक्ष्यन् सुतोऽधिरोक्ष्यन् आचिक्षिपे किल शिशुस् आचिक्षिपे किल शिशुस् सुतरां सुरुच्या सुतरां सुरुच्या आचिक्षिपे किल शिशुस् आचिक्षिपे किल शिशुस् सुतरां सुरुच्या सुतरां सुरुच्या दुःसन्त्यजा खलु भवद् दुष्यन्त्यजा खलु भवत् विमुखैरसूया विमुखैरसूया दुःसन्त्यजा खलु भवद् दुष्यन्त्यजा खलु भवत् विमुखैरसूया
विमुखैरसूयाम् अङ्केऽपितुः सुरुचिपुत्रकमुत्तमं तम् अङ्गेऽपितुः सुरुचिपुत्रकमुत्तमं तम् दृष्ट्वा ध्रुवः किल सुनीतिसुतोऽधिरोक्ष्यन् दृष्ट्वा ध्रुवः किल सुनीतिसुतोऽतिरोक्ष्यन् आचिक्षिपे किल शिशुः सुतरां सुरुच्य आचिक्षिपे किल शिशुस्तुतरां सुरुच्या दुःसन्त्यजा खलु भवद्विमुखैरसूया दुष्यन्त्यजा खलु भवत् विमुखैरसूया अङ्केऽपितुः सुरुचिपुत्रकमुत्तमं तम् दृष्ट्वा ध्रुवः किल सुनीतिसुतोऽधिरोक्ष्यन् आचिक्षिपे किल शिशुः सुतरां सुरुच्या दुःसन्त्यजा खलु भवद्विमुखैरसूया त्वन्मोहिते पितरि त्वन्मोहिते पितरि पश्यति दारवश्ये पश्यति तारवश्ये त्वन्मोहिते पितरि त्वन्मोहिते पितरि पश्यति दारवश्ये पश्यति तारवश्ये दूरं दुरुक्तिनिहतस् दूरं दुरुक्तिनिहतः स गतो निजाम्बाम् सगतो निजाम्बाम् दूरं दुरुक्तिनिहतस् दूरं दुरुक्तिनिहतः स गतो निजाम्बाम् सगतो निजाम्बाम् सापि स्वकर्मगति सन् तापि स्वकर्मगति सन् तरणाय पुंसाम् तरणाय पुंसाम् सापि स्वकर्मगति सन् सापि स्वकर्मगति सन् तरणाय पुंसाम् तरणाय पुंसाम् त्वत्पादमेव शरणम् त्वत्पादमेव शरणम् शिशवे शशंस शिशवे शशंस त्वत्पादमेव शरणम् त्वत्पादमेव शरणम् शिशवे शशंस शिशवे शशंस त्वन्मोहिते पितरि पश्यति दारवश्ये त्वन्मोहिते पितरि पश्यति तारवश्ये दूरं दुरुक्तिनिहतः स गतो निजाम्बाम् दूरं दुरुक्तिनिगतः स गतो निजाम्बाम् सापि स्वकर्मगति सन्तरणाय पुंसाम् तापि स्वकर्मगति सन्तरणाय पुंसाम् त्वत्पादमेव शरणं शिशवे शशंस त्वत्पादमेव शरणं शिशवे शशंस त्वन्मोहिते पितरि पश्यति दारवश्ये दूरं दुरुक्तिनिहतः स गतो निजाम्बाम् सापि स्वकर्मगति सन्तरणाय पुंसाम् त्वत्पादमेव शरणं शिशवे शशंस आकर्ण्यसोऽपि भवदर् आकर्ण्यसोऽपि भवदर् चननिश्चितात्मा चननिश्चितात्मा आकर्ण्यसोऽपि भवदर् आकर्ण्यसोऽपि भवदर् चननिश्चितात्मा चननिश्चितात्मा मानी निरेत्य नगरात् मानी निरेत्य नगरात् किल पञ्चवर्षः किल पञ्चवर्षः मानी निरेत्य नगरात् मानी निरेत्य नगरात् किल पञ्चवर्षः
किल पञ्चवर्षः सन्दृष्टनारदनिवेदित सन्दृष्टनारदनिवेदित मन्त्रमार्गः मन्त्रमार्गः सन्दृष्टनारदनिवेदित सन्दृष्टनारदनिवेदित मन्त्रमार्गः मन्त्रमार्गः त्वामारराध तपसा त्वामारराधतपसा मधुकाननान्ते मधुकाननान्ते त्वामारराध तपसा त्वामारराधतपसा मधुकाननान्ते मधुकाननान्ते आकर्ण्यसोऽपि भवदर्चननिश्चितात्मा आकर्ण्यसोऽपि भवदर्चननिश्चितात्मा मानी निरेत्य नगरात् किल पञ्चवर्षः मानी निरेत्य नगरात् किल पञ्चवर्षः सन्दृष्टनारदनिवेदितमन्त्रमार्गः सन्दृष्टनारदनिवेदितमन्त्रमार्गः त्वामारराध तपसा मधुकाननान्ते त्वामारराधतपसा मधुकाननान्ते आकर्ण्यसोऽपि भवदर्चननिश्चितात्मा मानी निरेत्य नगरात् किल पञ्चवर्षः सन्दृष्टनारदनिवेदितमन्त्रमार्गः त्वामारराध तपसा मधुकाननान्ते ताते विषण्णहृदये ताते वृषण्ण हृदये नगरीं गतेन नगरीं गदेन ताते विषण्णहृदये ताते विषण्ण हृदये नगरीं गतेन नगरीं गदेन श्रीनारदेन परिसान्त् श्रीनारदेन परिशान् वितचित्तवृत्तौ वितचित्तवृत्तौ श्रीनारदेन परिसान्त् श्रीनारदेन परिशान् वितचित्तवृत्तौ वितचित्तवृत्तौ बालस्त्वदर्पितमनाः बालस्त्वदर्पितमनाः क्रमवर्धितेन क्रमवर्धितेन बालस्त्वदर्पितमनाः बालस्त्वदर्पितमनाः क्रमवर्धितेन क्रमवर्धितेन नित्ये कठोरतपसा निन्ये कठोरतपसा किल पञ्चमासान् किल पञ्चमासान् निन्ये कठोरतपसा निन्ये कठोरतपसा किल पञ्चमासान् किल पञ्चमासान् ताते विषण्णहृदये नगरीं गतेन ताते विषण्ण हृदये नगरीं गदेन श्रीनारदेन परिसान्त्वितचित्तवृत्तौ श्रीनारदेन परिशान् वितचित्तवृत्तौ बालस्त्वदर्पितमनाः क्रमवर्धितेन बालस्त्वदर्पितमना क्रमवर्धितेन निन्ये कठोरतपसा किल पञ्चमासान् निन्ये कठोरतपसा किल पञ्चमासान् ताते विषण्णहृदये नगरीं गतेन श्रीनारदेन परिसान्त्वितचित्तवृत्तौ
बालस्त्वदर्पितमनाः क्रमवर्धितेन निन्ये कठोरतपसा किल पञ्चमासान् तावत्तपोबलनिरुच् तावत्तपोबलनिरुच् वसिते दिगन्ते वसिते दिगन्ते तावत्तपोबलनिरुच् तावत्तपोबलनिरुच् वसिते दिगन्ते वसिते दिगन्ते देवार्थितस्त्वमुदयत् देवार्तितस्त्वमुदयत् करुणार्द्रचेताः करुणार्द्रचेताः देवार्थितस्त्वमुदयत् देवादितस्त्वमुदयत् करुणार्द्रचेताः करुणार्द्रचेताः त्वद्रूपचिद्रसनिली त्वत्रूपचित्रसनिली नमतेः पुरस्तात् नमते पुरस्तात् त्वद्रूपचिद्रसनिली त्वत्रूपचित्रसनिली नमतेः पुरस्तात् नमते पुरस्तात् आविर्बभूविथ विभो आविर्बभूवित विभो गरुडाधिरूढः गरुडाधिरूढः आविर्बभूविथ विभो आविर्बभूवित विभो गरुडाधिरूढः गरुडाधिरूढः तावत्तपोबलनिरुच्छ्वसिते दिगन्ते तावत्तपोबलनिरुच् वसिते दिगन्ते देवार्थितस्त्वमुदयत्करुणार्द्रचेताः देवार्द्रितस्त्वमुदयत् करुणार्द्रचेताः त्वद्रूपचिद्रसनिलीनमतेः पुरस्तात् त्वत्रूपचित्रसनिली नमते पुरस्तात् आविर्बभूविथ विभो गरुडाधिरूढः आविर्बभूवित विभो गरुडाधिरूढः तावत्तपोबलनिरुच्छ्वसिते दिगन्ते देवार्थितस्त्वमुदयत्करुणार्द्रचेताः त्वद्रूपचिद्रसनिलीनमतेः पुरस्तात् आविर्बभूविथ विभो गरुडाधिरूढः त्वद्दर्शनप्रमदभार त्वद्दर्शनप्रमदभार तरङ्गितं तं तरङ्गितं तं त्वद्दर्शनप्रमदभार त्वद्दर्शनप्रमदभार तरङ्गितं तं तरङ्गितं तं दृग्भ्यां निमग्नमिव रूप दृग्भ्यां निमग्नमिव रूप रसायने ते रसायने ते दृग्भ्यां निमग्नमिव रूप दृग्भ्यां निमग्नमिव रूप रसायने ते रसायने ते तुष्टूषमानमवगम्य तुष्टूषमाणमवगम्य कपोलदेशे कपोलदेशे तुष्टूषमाणमवगम्य तुष्टूषमाणमवगम्य कपोलदेशे कपोलदेशे संस्पृष्टवानसिदरेण संस्पृष्टवानसिदरेण तथादरेण तथादरेण
संस्पृष्टवानसिधरेण संस्पृष्टवानसि धरेण तथादरेण तथादरेण त्वद्दर्शनप्रमदभारतरङ्गितं तम् त्वद्दर्शनप्रमदभार तरङ्गितं तम् दृग्भ्यां निमग्नमिव रूपरसायने ते दृग्भ्यां निमग्नमिव रूपरसायने ते तुष्टूषमानमवगम्य कपोलदेशे तुष्टूषमाणमवगम्य कपोलदेशे संस्पृष्टवानसिधरेण तथादरेण संस्पृष्टवानसि तरेण तदादरेण त्वद्दर्शनप्रमदभारतरङ्गितं तम् दृग्भ्यां निमग्नमिव रूपरसायने ते तुष्टूषमानमवगम्य कपोलदेशे संस्पृष्टवानसिधरेण तथादरेण तावद्विबोधविमलम् तावद्विबोधविमलम् प्रणुवन्तमेनम् प्रणुवन्तमेनम् तावद्विबोधविमलम् तावद्विबोधविमलम् प्रणुवन्तमेनम् प्रणुवन्तमेनम् आभाषतास्त्वमवगम्य आभाषतास्त्वमवगम्य तदीयभावम् तदीयभावम् आभाषतास्त्वमवगम्य आभाषतास्त्वमवगम्य तदीयभावम् तदीयभावम् राज्यं चिरं समनुभूय राज्यं चिरं समनुभूय भजस्व भूयः भजस्व भूयः राज्यं चिरं समनुभूय राज्यं चिरं समनुभूय भजस्व भूयः भजस्व भूयः सर्वोत्तरं ध्रुवपदम् सर्वोत्तरं ध्रुवपदम् विनिवृत्तिहीनम् विनिवृत्तिहीनम् सर्वोत्तरं ध्रुवपदम् सर्वोत्तरं ध्रुवपदम् विनिवृत्तिहीनम् विनिवृत्तिहीनम् तावद्विबोधविमलं प्रणुवन्तमेनम् तावद्विबोधविमलं प्रणुवन्तमेनम् आभाषतास्त्वमवगम्य तदीयभावम् आभाषतास्त्वमवगम्य तदीयभावम् राज्यं चिरं समनुभूय भजस्व भूयः राज्यं चिरं समनुभूय भजस्व भूयः सर्वोत्तरं ध्रुवपदं विनिवृत्तिहीनम् सर्वोत्तरं ध्रुवपदं विनिवृत्तिहीनम् तावद्विबोधविमलं प्रणुवन्तमेनम् आभाषतास्त्वमवगम्य तदीयभावम् राज्यं चिरं समनुभूय भजस्व भूयः सर्वोत्तरं ध्रुवपदं विनिवृत्तिहीनम् इत्यूचिषि त्वयि गते इत्यूचिषि त्वयि गदे नृपनन्दनोऽसा नृपनन्दनोऽसा इत्यूचिषि त्वयि गते इत्यूचिषि त्वयि गते नृपनन्दनोऽसा नृपनन्दनोऽसा आनन्दिताखिलजनो आनन्दिता किल जनो
नगरीमुपेतः नगरीमुपेतः आनन्दिताखिलजनो आनन्दिता किल जनो नगरीमुपेतः नगरीमुपेतः रेमे चिरं भवदनु रेमे चिरं भवदनु ग्रहपूर्णकामः ग्रहपूर्णकामः रेमे चिरं भवदनु रेमे चिरं भवदनु ग्रहपूर्णकामः ग्रहपूर्णकामः ताते गते च वनमा ताते गदे च वनमा धृतराज्यभारः धृतराज्यभारः ताते गते च वनमा ताते गदे च वनमा धृतराज्यभारः धृतराज्यभारः इत्यूचिषि त्वयि गते नृपनन्दनोऽसा इत्यूचिषि त्वयि गते नृपनन्दनोऽसा आनन्दिताखिलजनो नगरीमुपेतः आनन्दिता किल जनो नगरीमुपेतः रेमे चिरं भवदनुग्रहपूर्णकामः रेमे चिरं भवदनुग्रहपूर्णकामः ताते गते च वनमादृतराज्यभारः ताते गदे च वनमातृतराज्यभारः इत्यूचिषि त्वयि गते नृपनन्दनोऽसा आनन्दिताखिलजनो नगरीमुपेतः रेमे चिरं भवदनुग्रहपूर्णकामः ताते गते च वनमादृतराज्यभारः यक्षेण देवनिहते यक्षेण देव निहते पुनरुत्तमेऽस्मिन् पुनरुत्तमेऽस्मिन् यक्षेण देवनिहते यक्षेण देव निहते पुनरुत्तमेऽस्मिन् पुनरुत्तमेऽस्मिन् यक्षैः स युद्धनिरतो यक्षैः स युद्धनिरतो विरतो मनुक्त्या विरतो मनुक्त्या यक्षैः स युद्धनिरतो यक्षैः स युद्धनिरतो विरतो मनुक्त्या विरतो मनुक्त्या शान्त्या प्रसन्नहृदया शान्ता प्रसन्नहृदया धनदादुपेतात् धनदादुपेतात् शान्त्या प्रसन्नहृदया शान्त्या प्रसन्नहृदया धनदादुपेतात् धनदादुपेतात् त्वद्भक्तिमेव सदृढाम् त्वद्भक्तिमेव सुदृढाम् अवृणोन्महात्मा अवृणोन्महात्मा त्वद्भक्तिमेव सुदृढाम् त्वद्भक्तिमेव सुदृढाम् अवृणोन्महात्मा अवृणोन्महात्मा यक्षेण देवनिहते पुनरुत्तमेऽस्मिन् यक्षेण देव निहते पुनरुत्तमेऽस्मिन् यक्षैः स युद्धनिरतो विरतो मनुक्त्या यक्षैः स युद्धनिरतो विरतो मनुक्त्या शान्त्या प्रसन्नहृदया धनदादुपेतात् शान्त्या प्रसन्नहृदया धनदानुपेतात् त्वद्भक्तिमेव सुदृढामवृणोन्महात्मा
त्वद्भक्तिमेव सुदृढाम् अवृणोन्महात्मा यक्षेण देव निहते पुनरुत्तमेऽस्मिन् यक्षैः स युद्धनिरतो विरतो मनुक्त्या शान्त्या प्रसन्नहृदया धनदादुपेतात् त्वद्भक्तिमेव सुदृढामवृणोन्महात्मा अन्ते भवत्पुरुषनीत अन्धे भवत्पुरुषनीत विमानयातो विमानयातो अन्ते भवत्पुरुषनीत अन्ते भवत्पुरुषनीत विमानयातो विमानयातो मात्रा समं ध्रुवपदे मात्रा समं ध्रुवपदे सुदितो यमास्ते सुदितो यमास्ते मात्रा समं ध्रुवपदे मात्रा समं ध्रुवपदे सुदितो यमास्ते सुदितो यमास्ते एवं स्वभृत्य जनपा एवं स्वभृत्य जनपा लनलोलधीस्त्वं लललोलधिस्त्वम् एवं स्वभृत्य जनपा एवं स्वभृत्य जनपा लनलोलधीस्त्वं लनलोलधिस्त्वम् वातालयाधिपनिरुन्धि पातालयाधिपनिरुन्धि ममामयौघान् ममामयौगान् वातालयाधिपनिरुन्धि वातालयाधिपनिरुन्धि ममामयौघान् ममामयौगान् अन्ते भवत्पुरुषनीतविमानयातो अन्धे भवत्पुरुषनीत विमानयातो मात्रा समं ध्रुवपदे सुदितो यमास्ते मात्रा समं ध्रुवपते मुदितो यमास्ते एवं स्वभृत्य जनपालनलोलधीस्त्वम् एवं स्वभृत्य जनपा लनलोलधिस्त्वम् वातालयाधिपनिरुन्धि ममामयौघान् वातालयाधिपनिरुन्धि ममायौगान् अन्ते भवत्पुरुषनीतविमानयातो मात्रा समं ध्रुवपदे सुदितो यमास्ते एवं स्वभृत्य जनपालनलोलधीस्त्वं वातालयाधिपनिरुन्धि ममामयौघान् सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द श्री गुरुवायूरप्पा चरणं नारायण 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 नारायण